राधे राधे। सर्वे कथं सन्ति? अहम् इदानीम् अस्मि अन्नपूर्णा मन्दिरम्। माता अन्नपूर्णा देवी मध्ये अस्ति। तस्याः दक्षिणतः माता सरस्वती, तस्याः वामतः माता दुर्गा विराजते। सर्वे पश्यन्तु मित्राणि, एतत् मन्दिरं कुत्र अस्ति? एतत् मन्दिरं त्र्यम्बकेश्वरे अस्ति। आम्, त्र्यम्बकेश्वरे एतत् मन्दिरं विराजते। तर्हि यदि कोऽपि त्र्यम्बकेश्वरं प्रति आगच्छति तर्हि अवश्यमेव अत्र आगच्छतु। सर्वे आगच्छन्तु। मन्दिरस्य अन्तः कथं रूपेण चित्रेण सुन्दरतया निर्माणं भवति मित्राणि, पश्यन्तु। मह्यं बहु रोचते, तर्हि अहं मम दर्शकानां कृते दर्शयामि। सत्यं बहु सुन्दरतया चित्रेण निर्माणं भवति। सर्वे पश्यन्तु। माता अन्नपूर्णा देव्यै नमो नमः। माता अन्नपूर्णा तत्र अस्ति, तया सह हनुमान् अपि अस्ति, शिवलिङ्गमपि अस्ति। नमो नमः।